नीलमथ पुराणम ओम स्वस्ति श्री गणेशाय नमः। नमो भगवते वासुदेवाय ओम श्रीनिवासं हरिं देवं वरदं परमेश्वरं त्रैलोक्यनाथं गोविंदं प्रणम्याक्षरमव्ययम् परीक्षित वंशभृत् श्रीमान् नृपतिर्जनमेजयः प्रपच्छ शिष्यं व्यासस्य वैशंपायनमस्तिकात् श्रीजनमेजयः। महाभारतसंग्रामे नानादेशनराधिपाः महाशूराः समायाताः पितॄणां मये महात्मनां कथं काश्मीरको राजा नायातस्तत्र कीर्तय। पाण्डवैर्धार्तराष्ट्रैर्वा न वृतं हस कथं नृपः कश्मीरमण्डलं चैव प्रधानं जगति स्थितम्। वैशंपायनः वासुदेवं स्वयंवरे जगाम माधवं योद्धुं चतुरंगबलान्वितः। तत्र तस्याभवद्युद्धं वासुदेवेन धीमता। यादृशं वासुदेवस्य नरकेन सहाभवत् ततः स वासुदेवेन सुयुद्धे विनिपातितः। अन्तर्वन्तीं तस्य पत्नीं वासुदेवोऽभिषेचयत्। भविष्यत्पुत्रराज्यार्थं तस्य देशस्य गौरवात् ततः सा शिशुवे पुत्रं बालङ्गोनन्दसंज्ञितं। बालभावात् पाण्डुसुतैर्नानीतः कौरवैर्न वा जनमेजयः। देशस्य गौरवं चक्रे किमर्थं द्विजसत्तम। वसुदेवो महात्मा यद् अभ्यषिच्यत् स्वयं श्रियं। वैशंपायनः यैव देवी उमासैव कश्मीरा नृपसत्तम। आसीत् सरः पूर्णं जलं सुरम्यं सुमनोहरं कल्पारम्भा प्रभृति यत् पुरा मन्वन्तराणि षट्। अस्मिन् मन्वन्तरे जातं विषयं सुमनोहरं शालिमालाकुलं स्फीतं सत्फलाद्यैः समन्वितं स्वाध्यायध्याने निरतैर्यज्ञशीलैर्जनैर्युतं तपस्विभिर्धर्मपरैर् वेदवेदाङ्गपारगैः क्षत्रियैः सुमहाभागैः सर्वशस्त्रास्त्रपारगैः वैश्यवैर्वृत्तिपरैर्द्विजातिपरिचा देवताय नोपेतं सर्वतीर्थमयं शुभम्। पृथिव्यां यानि तीर्थानि तानि तत्र नराधिप ऋष्याश्रमसु संबाधं शीतातापसुखं शुभम्। अदृश्यं परराष्ट्राणां तद्भयानामको विदं गोष्वनागानि बहुलं दुर्भिक्षानन्तकवर्जितम्। अदेवमातृकं रम्यं पुण्यं प्राणभृतं हितं सर्वसस्य गुणोपेतं यनातकं बहुप्रजं। सुकुमाराभिर्देवालयसमश्रितं श्रियं दुष्टैर्भुजङ्गशार्दूलम् अहिषक्षैर्विवर्जितम्। ब्रह्मघोषधनुघोषणीत्योत्सवसमाकुलं केलिप्राजजनाकीर्णं नित्यहृष्टैर्जनैर्वृतम्। उद्यानारामसम्बाध्यं
वीणापतनादितं नित्यशौण्डजनोपेतं सतां हृदयवल्लभं नानापुष्पफलोपेतं नानाद्रुमलतोषधं नानामृगगणाकीर्णं सिद्धचारणसेवितं कश्मीरामण्डलं पुण्यं सर्वतीर्थमरिन्दम तत्र नागर्दाः पुण्यास्तत्र पुण्यः शिलोच्चयाः तत्र नद्यस्तथा पुण्यः पुण्यानि च सरांस्यपि देवालया महापुण्यास्तेषां चैव तथाश्रमाः तस्य मध्येन निर्याता सीमन्तमिव कुर्वती वितस्ता परमादेवी साक्षाद् द्विमनगोद्भवा जनमेजय उवाच मन्वन्तरेषु पूर्वेषु यदासीत् विमलं सरः कथं वैवस्वते जातं तन्मण्डलमिति द्विज वैशम्पायनः इममर्थं पुरा जातु गोनन्दख्यो नृपोत्तमः तीर्थयात्राप्रसङ्गेन बृहदश्वमुपागतं पूजयित्वा स नृपतिः पृच्छ नृपस्तत्सत्तम गोनन्द उवाच मन्वन्तरेषु पूर्वेषु नासीद्येषमिदं किल कश्मीराख्यं बभूवास्मिन् कथं वैवस्वतान्तरे बृहदश्व उवाच राशिभोगो रवेर्मास सौर्य इत्याभिधीयते ऋतुस्तु मासौ द्वौ ज्ञेयावयनं च ऋतुत्रयम् अयने द्वे तथैवाब्दम् अब्दानां नृपसङ्ख्याया द्वात्रिंशत्सहस्राणि लक्षाणां च चतुष्टयम् प्रोक्तं कलियुगं राजन् द्विगुणं द्वापरं स्मृतं त्रिगुणं च तथा त्रेता कृतज्ञेयं चतुर्गुणं चतुर्युगैकसप्तत्या मन्वन्तरमिहोच्यते तस्मिन्मन्वन्तरे तीयते प्रजास्थावरजङ्गमाः भूर्लोकमाश्रिता सर्वानाशमायान्ति सर्वशः एकार्णवं जगत्सर्वं तदा भवति भूतले हिमवान् हेमकूटश्च निषधो नीलपर्वतः श्वेतश्च शृङ्गवान् मेरुर्माल्यवान् गन्धमादनः महेन्द्रो मलयः सह्य शुक्तिमान् ऋक्ष्यवानपि विन्ध्यश्च पारियात्रश्च न विनश्यन्ति पर्वता शेषं विनश्यति सर्वं जम्बुद्वीपमहमशेषतः तदा विनष्टे लोकेऽस्मिन् महादेवः स्वयं प्रभुः आपो भूत्वा स्वयं लोके तिष्ठत्यस्मिन् समन्ततः सती देवी स्वयं काले तस्मिन्नोक्त्वं करोति वै मनुर्भविष्यस्तस्मिस्तु सर्वबीजानि मायया तदा स्थापयते राजंस्ताञ्चनावं जगद्गुरुः मत्स्यरूपधरो विष्णुः शृङ्गे कृत्वापकर्षति आकृष्णावन्तान् देवस्तस्मिन् पर्वतमस्तके बुद्ध्वा व्रजति भूपाल यविज्ञातान् तदा गतिम् इदं च शिखरं पश्य देशेऽस्मिन् नृपपश्चिमे नौबन्धनमिति ख्यातं पुण्यं पापभयापहं कृततुल्ये तदा काले
व्यतीते तु मनुस्तदा व्यदधाति प्रजा सर्गम् यथा पूर्वमरिन्दमा नौ देहेन सती देवी भूमिर्भवति पार्थिव तस्यां तु भूमौ भवति सरस्तु विमलोदकम् षड्योजनायतं रम्यं तदर्धेन च विस्तृतं सती देशमिति ख्यातं देवा क्रीडन्मनोहरम् आकाशमिव गम्भीरं जलजैश्च विराजितं शीतलामलपानीयं सर्वभूमिमनोहरम् अस्मिन् वैवस्वते प्राप्ते राजन्मन्वन्तरे किल मारीचाय ददौ दश कश्यपाय त्रयोदश स्वसुतः पार्थिवश्रेष्ठ तासान्नामानि मे शृणु अदितेस्तनया देवा दितेर्दैत्यास्तथैव च दनायुषाया वृत्रस्तु भद्रास्तु सुरभेः सुताः यक्षश्च राक्षसाश्चैव खशायास्तनयाः स्मृताः ऐरावतस्तु इरापुत्रः प्रवायादशगायनाः मुनेः प्रसवमुक्तं हि दिव्यमप् सरसाङ्गणम् कालायाः कालकल्पाश्च कालकेयः सुताः स्मृताः दानवाश्च दनुः पुत्राः क्रोधायाः कन्यकादश कद्रुश्च तनया नागा विनतायास्तथा सुतौ गरुडारुणौ विज्ञेयौ पक्षिणां प्रवरौ नृप कद्रुश्च विनता चैव स्पर्धमाने परस्परं विधानयोगात् सततं चक्रतुर्वैरमुत्तमं कदाचिद्मृतोद्भूतं दृष्टोच्चैश्रवसंहयं श्वेतं जगादविनता कद्रुश्चाठये तथा स्थिता कृष्णबालमहं मन्ये तमश्वं विनते सदा इत्याह कद्रुर्विनतां पण आसीत् तयोस्तदा अश्वं प्रति महीनाथ दास्यभावेऽथ सर्वथा प्रेरितास्तु ततः पुत्राः कद्रुवागत्वा तथा विधुः ततस्ते कृष्णबालन्तं दृष्ट्वा तुरगमुत्तमं कद्रुर्जितास्य वोचत् तां विनताञ्चारुदर्शनां तास्येज्जितान्तु विनतां गरुडः सुमहायशाः मोक्षयामास चारुत्य सोमं शक्रान् महाबलः शक्राश्चैव वरं लेभे पन्नगानां च भक्षणं मातु वैरानुबन्धेन भक्षयामास पन्नगां भक्ष्यमानेषु नागेषु गरुडेन महात्मना वासुकिः शरणं प्रायात् देवदेवं जनार्दनम् नमोऽस्तु शार्ङ्गगदासिपाणे नमोऽस्तु ते दानवनाशनाय नमोऽस्तु ते पद्मजसंस्तुताय नमोऽस्तु ते लोकहिते रताय नमोऽस्तु ते वसवनन्दनाय नमोऽस्तु ते भक् वरप्रदाय नमोऽस्तु ते सत्पथदर्शनाय
नीलन लीन द्युति चारुवर्ण्यम् संतप्त हाटक निभे वसने वसानम् क्षीरोदकन्यार्पित पाद पद्मन् देवं प्रपन्नोऽस्म्यनघं वरेण्यं परं पुराणं परमं सनातनं तमादिदेवं प्रणतोऽस्मि भक्त्या फणवलीरन्तसहस्रचित्रे शेषस्य भोगे विमले विशेषे लोकस्य सर्वस्य तु चिन्तनाय चिन्तयानः शुभाशुभं रक्ष ममाद्य देव खगपतिरति चण्डभीमवेगो मम कुलमाशु विनाशयत्यनन्त कुरु मुनिवर संस्तुताद्य रक्षाम् पवनबलं विनि वारयस्वताक्षम् बृहदश्व उवाच तमाह वासुकिं देवो भगवान् भयविह्वलं सती देशेऽत्र पुण्योदये सरस्यम्बरसन्निभे धर्मिष्ठैः सहितो नागैर्वसवामितविक्रम तस्मिन् सरसि ये स्थानं करिष्यन्ति भुजङ्गमा तस्या हि शत्रुर्वै नहि निष्यन्ति जीवितं सती देशे कृतस्थानं तिष्ठन्तमुत्कुतो भयं नहनिष्यति नागेन्द्र नागारिर्मम वाहन सती देशे च ये नागा वसिष्यन्ति महाबलाः राज्ये महाभागत्वन्नीलम् अभिषेचय वासुकिश्च तथा चक्रे देवदेवस्य भाषितं तत्र स्थानां च नागानां नासीद गरुडतो भयम् कदाचित् सरस्तस्यति रेम्बुरुहलोचनः शक्रश्चिक्रीडसंहिता पौल्लोम्या पार्थिवोत्तमः क्रीडमानस्य शक्रस्य तन्देशं कालचोदितः सङ्ग्रहो नाम दैत्येन्द्रः प्राप्तः परमदुर्जयः तस्य दृष्ट्वा सचिन्रेतः प्रस्कन्नं सलिलाशये स च कामवशोन्मत्तः शचीहरणलालसः ततश्चक्रेण सङ्ग्रामे पूर्णे संवत्सरं गतं वर्षमासीत् तयोर्युद्धं शक्रसङ्ग्रहयोः पुरा संवत्सरान्ते तं हत्वा शक्रस्त्रिदशपूजितः जगाम त्रिदैवं देवः पूज्यमानो लयैः तस्मिन् सरसि यत्तस्य सङ्ग्रहस्य दुरात्मनः प्रस्कन्नं पतितं रेतः तस्मज्जातो जले शिशुः कृपया स शिशुर्नागैर्जले तस्मिन् विवर्धितः यस्मादयं जले जातस्तस्मादेष जलोद्भवः आराध्य तपसा लेभे वरं देवात् पितामहात् जले मरत्वं माया च विक्रमं चातुलं तथा लब्धमायस्तु दैत्येन्द्रो
भक्षयामास मानवान् समीपे सरसस्तस्य नानादेशेष्वस्थितान् दार्वाभिर्सारगान्धारज् हूण्डरशकान् खशान् तङ्गणान् माण्डवान् मद्रान् अन्तर्गिभिः बहिर्गिरीन्।